ॐ बन्धुक कांचन निभं रुचि रक्षमालां पाशांकुशौ च वरदां निज बाहु दण्डैः बिभ्राणबिंदु शकलाभरणं त्रिनेत्रं अर्धांबिकेशमनिशं वपुराश्रयामि। राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः। ऋषिरुवाच चकार कोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे। हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोध मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्तष्टौष्टपुटा क्रुद्धाः हन्तुं देवीमुपाययुः। आजगाम महावीर्यः शुम्भो विश्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः। ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रम् मेघयोरिव वर्षतोः। छिच्छेदास्ताञ्चरांस्ताभ्यां चण्डिकाश्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरम्। निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन् मूर्ध्नि सिंहं देव्या वाहनमुत्तमम्। ताडिते वाहने देवि क्षुरप्रेणासि मुत्तमम् निशुम्भस्याशु चिच्छेद चर्म चाप्यष्टचन्द्रकम्। छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागता। कोपाद्मातो निशुम्बोध शूलं जग्राहदानवः आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत्। आविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता। ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम् आगत्य देवी बाणौघैः अपातयत भूतले। तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकां। सरतस्तस्तथात्युच्चैः गृहीत परमायुधैः भुजैरष्टाभिरतुलैः व्याप्याशेषं बभौ नभः। तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्याशब्दं चापि धनुषः चकारातीव दुःसहम्। पूरयामास ककुभो निजघण्टास्वरेण च समस्तदैत्यसैन्यानां तेजोवधविधायिना। ततः सिंहो महानादैः
यागिते भमहामदैहि पूरयामास गगनं गा तथोपदिशो दश ततकाली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः अट्टट्टहा समशिवं शिवदूती चकारः तै शब्दैरसुरास्त्रेसुः शुम्भक्पोपं परं ययौ दुरात्मन् तिष्ठतिष्ठेति व्याजहाराम्बिकायगा तदा जयत्यभिहितं देवैराकाश संस्थितैः शुम्भेनागत्य या शक्तिः मुक्ता ज्वालातिभीषण आयान्ति वह्निकूटाभ सा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घात निस्वनो घोरो जितवान् अवनीपते शुम्भ मुक्तान् शरान् देवि शुम्भस्तत्प्रहितान् शरान् चिच्छेद स्वशरैरुग्रैः शतशोध सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजगानतम् स तदाभिहतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुखः आजघानशरैर्देवी कालीं केसरिणं तथा पुनश्च कृत्वा बाहूनाम् अयुतं धनुजेश्वरः चक्रायुधेन दितिजः छादयामास चण्डिकाम् ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेद तानि चक्राणि स्वशरैः सायकांश्चतान् ततो दिशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यदावत वै हन्तुम् दैत्यसेना समावृतः तस्या पतत एवाशु गदां चिच्छेद चण्डिका खड्गेन शितधारेण स च शूलं समाददे शूलहस्तं समायान्तं निशुम्भममरार्दनं हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्निसृतो परः महाबलो महावीर्यः तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवि प्रहस्य स्वनवत्ततः शिरश्चिच्छेद खड्गेन ततो सावपतद्भुवि ततः सिंहश्चखादोग्र दंष्ट्राक्षुण्णशिरोधरान् असुरांस्तांस्तथा काली शिवदूती तथा परान् कौमारी शक्तिनिर्भिन्नाः केचिन्नेषुन्महासुराः ब्रह्माणी मन्त्रपूतेन तो येनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नापेदुस्तथा परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्या दानवाकृताः वज्रेण चैन्द्रीहस्ताग्र विमुक्तेन तथा परे केचिद्विनेशुरसुराः केचिन्नष्टा महाहवात् भक्षिताश्चा परे काली शिवदूती मृगाधिपैः
चिराम रविचंद्र वल्ली नेत्राम धनुषरयुताम कुशपाशशूलम रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेर्दुलेखां ऋषिरुवाच निशुम्भं निखतं दृष्ट्वा भ्रातरं प्राणसंमितं हन्यमानं बलं चैव शुम्भक्रुद्धो ब्रवीद्वजः बलावलेपाद्दुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे याति मानिनी देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्यैता दुष्टमय्येव विशन्त्यो मद्विभूतयः ऋषिरुवाच ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयं तस्या देव्यास्तनौ जग्मुरेकैवासीत्तदाम्बिका देव्युवाच अहं विभूत्या बहुभिः इह रूपैर्यदास्थिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव ऋषिरुवाच ततः प्रववृते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानां असुराणां च दारुणं शरवर्षैषितैः शस्त्रैः तथास्त्रैश्चैव दारुणैः तयोर्युद्धम् अभूद्भूयः सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतशो मुमुचे यान्यथाम्बिका भवञ्जतानि दैत्येन्द्रः तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी भवञ्जलीलयैवोग्र हुङ्कारोच्चारणादिभिः ततः शरशतैर्देवीम् आच्छादयतसोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेददेवी चक्रेण तामप्यस्य करे स्थिताम् ततः खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यधावत् तदा देवीं दैत्यानामधिपेश्वरः तस्यापतत एवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैश्चितैर्बाणैश्चर्म चार्ककरामलम् हताश्वः स तदा दैत्यश्चिन्नधन्वा विसारथिः जग्राहमुद्गरं घोरम् अम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् स मुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजसहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका नियुद्धं खेतदा दैत्यश्चण्डिका च परस्परं चक्रदुःप्रथमं सिद्धमुनिविस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेप धरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तं ततो देवि सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि स गता सुप्पपातोर्व्यां देवी शूलाग्रवीक्षतः
चालयन् सकलां पृथ्वीं साब्धिद्वीपां सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवाप निर्मलं चाभवन्नभः उत्पातमेघासोल्काये प्रागासंस्थे शमं ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वाललितं जगुः अवादयं स्थतैवान्ये न ऋतुश्चाप्सरोगणाः वपुः पुण्यास्तथा वाताः सुप्रभो भूदिवाकरः जज्ज्वलुश्चाग्नयः शान्ताः शान्ता दिग्जनितस्वनाः विद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदां कुशपाशाभीतिकरां प्रभजे भुवनेशी ऋषिरुवाच देव्याः ते तत्र महासुरेन्द्रे सेन्द्रासुरावन्निपुरोगमास्तां कात्यायनीं तुष्टुभुरिष्टलाभात् विकाशिवक्त्राब्जविकाशिताशाः देवि प्रपन्नार्तिहरे प्रसीद प्रसीद मातज्जगदोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवि चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयैतत् आप्यायते कृत्स्नमलङ्घ्य वीर्ये त्वं वैष्णवी शक्तिरनन्त वीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्या समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत् का ते स्तुतिस्तव्यपरा परोक्तिः सर्वभूता यदा देवि स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तुतये का वा भवन्तु परमुक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गते देवि नारायणि नमोऽस्तु ते कलाकाष्ठादिरूपेण परिणामप्रदायिनि विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते सृष्टिस्थितिविनाशानां शक्तिभूते सनातने गुणाश्रये गुणमये नारायणि नमोऽस्तु ते शरणागतदीनार्थ परित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तु ते हंसयुक्तविमानस्ते ब्रह्माणी रूपधारिणी कौशाम्भक्षरिके देवि नारायणि नमोऽस्तु ते त्रिशूलचन्द्राहिधरे
महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमोस्तुते। मयूर कुक्कुटवृदे महाशक्तिधरे रघे कौमारी रूप संस्थाने नारायणी नमोस्तुते। शंख चक्र गदा शार्ङ्ग गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमोस्तुते। गृहीतोग्र महाचक्रे दंष्ट्रोद्धृत वसुंधरे वराह रूपिणि शिवे नारायणी नमोस्तुते। नृसिंह रूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्य त्राण सहिते नारायणी नमोस्तुते। किरीटिनि महावज्रे सहस्रनयनोज्वले वृत्रप्राणहरे चैन्द्री नारायणी नमोस्तुते। शिवदूती स्वरूपेण हत दैत्य महाबले घोर रूपे महारावे नारायणी नमोस्तुते। दंष्ट्राकराल वदने शिरोमाला विभूषणे चामुंडे मुंडमथने नारायणी नमोस्तुते। लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रि महाविद्ये नारायणी नमोस्तुते। मेधे सरस्वती वरे भूतिबाभ्रवितामसि नियते त्वं प्रसीदेशे नारायणी नमोस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते वयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोस्तुते। एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनि नमोस्तुते। ज्वालाकरालमत्युग्रं अशेषासुरसूदनं त्रिशूलं पातु नो भीतेः भद्रकाली नमोस्तुते। हिनस्ति दैत्यतेजांसि स्वनेनापूर्यया जगत् साघण्डा पातु नो देवी पापेभ्यो नः सुतानिव असुरा सृग्वसा पङ्क चर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वां नता वयम्। रोगानशेषान् अपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति। एतत्कृतं यत् कदनं त्वयाद्य धर्मद्विषां देवि महासुराणां रूपैरनेकै बहुधात्ममूर्तिं कृत्वाम्बिके तत् प्रकरोति कान्या। विद्यासु शास्त्रेषु विवेकदीपेषु वाद्येषु वाक्येषु च का त्वदन्या मम त्वगर्तेति महान्धकारे बिभ्रामयत्येतदतीव विश्वम्। रक्षांसि यत्रोग्रविषाश्च नागा यत्रारयोदस्युबलानि यत्र दावानलो यत्र तदाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वं। विश्वेश्वरि त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं। विश्वेश वन्द्या भवति भवन्ति विश्वाश्रयाये त्वयि भक्ति नम्राः। देवि प्रसीद परिपालय नोरि भीतेः नित्यं
यथासुरवदादधुनैव सद्यः पापानि सर्वजगतां प्रशमं नयाशु उत्पादपादजनितांश्च महोपसर्गानि प्रणतानां प्रसीदत्वं देवि विश्वार्तिहारिणि त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव। देव्युवाच वरदाहं सुरगणा वरं यन्मनसेच्छथ तं वृणुध्वं प्रयच्छामि जगताम् उपकारकम्। देवावूचुः सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम्। देव्युवाच वैवस्वतेन्दरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्यावुत्पत्स्येते महासुरौ। नन्दगोपकुले जाता यशोदा गर्भसम्भव ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तां स्तु दानवान् वक्षयन्त्याश्च तानुग्रान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिमीकुसुमोपमाः। ततो मां देवता स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकाम्। भूयश्च शतवार्षिक्याम् अनावृष्ट्यामनम्भसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्ययोनिजा। ततशतेन नेत्राणां निरीक्षिष्यामि यन्मुनीं कीर्तयिष्यन्ति मनुजाः शताक्षीमिति मां ततः। ततोऽहमखिलं लोकम् आत्मदेहसमुद्भवैः भरिष्यामि सुराशाकैः आवृष्टे प्राणधारकैः। शाकम्भरीति विख्यातिं तदा यास्याम्यहं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरम्। दुर्गा देवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले। रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः। भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदारुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्ख्येय षट्पदं त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरम्। भ्रामरीति च मां लोकास्तदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्याम्यरिसंक्षयम्।
विद्युद्धामसमप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिकरवालखेटविलसत् हस्ताभिरासेवितां हस्तैश्चक्रगदासिखेटविशिखां चापं गुणं तर्जनीं बिभ्राणां अनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। देव्युवाच येभिस्तवैश्च मां नित्यं स्तोष्यते यः समाहितः तस्याहं सकलां बाधां नाशयिष्यामि असंशयम्। मधुकैडभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वत् वधं शुम्भनिशुम्भयोः। अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम्। न तेषां दुष्कृतं किञ्चित् दुष्कृतोऽथान चापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनम्। शत्रुतो न भयं तस्य दस्युतो वा न राजतः न शस्त्रानलतो यौघात् कदाचित् सम्भविष्यति। तस्मान् ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत्। उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयेन्मम। यत्रैतत्पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम्। बलिप्रदाने पूजाया अग्निकार्ये महोत्सवे सर्वं ममैतच्छरितम् उच्चार्यं श्राव्यमेव च। जानता वापि बलिपूजां तथा कृतां प्रतीक्षिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतम्। शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः। सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान्। रिपवः संक्षयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वताम्। शान्तिकर्मणि सर्वत्र
तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम उपसर्गाशमं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च नरैर्दृष्टं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकं सङ्घातभेदे च नृणां मैत्रीकरणमुत्तमम् दुर्वृत्तानामशेषाणां बलहानिकरं परं रक्षो भूतपिशाचानां पठनादेवनाशनं सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्ध्यधूपैश्च गन्धदीपैस्ततोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सकृत् सुचरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणं तस्मिं श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिस्तुतयो याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुजातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वर्ध्यो बन्धगतोऽपि वा आघूर्णितो वा तेन स्थितः पोते महार्णवे पतत्सु चापि शस्त्रेषु सङ्ग्रामे भृजदारुणे सर्वबाधासु घोरासु वेदनाभ्यर्जितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्येत सङ्कटात् मम प्रभावा सिंहाद्या दस्यवो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयत तेऽपि देवा निरातङ्काः स्वाधिकारान् यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः
दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधि जगद्विध्वंसिनी तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषा पातालमाययुः एवं भगवती देवी सा नित्यापि पुनः पुनः संभूय कुरुते भूप जगत परिपालनम्। तन्मोह्यते विश्वं सैव विश्वं प्रसूयते सायाचिता च विज्ञानं तुष्टा ऋद्धिं प्रयच्छति व्याप्तं तयैतत् सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले ऋणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैः धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिं धर्मे गतिं शोभा। मण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीतिः धारयन्तीं शिवां भजे। ऋषिरुवाच एतत्ते कथितं भूप देवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी ययेदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता सैव नृणां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः स नराधिपः प्रणिपत्य महाभागं तमृषिं शंसितव्रतं निर्विण्णोति ममत्वेन राज्यापहरणेन च। जगामसद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थमम्बाया नदीपुलिन संस्थितः स च वैश्यस्तपस्तेऽपे देवी सूक्तं परं जपन् तौ तस्मिन् पुलिने देव्याः कृत्वा मूर्तिं महीमयीम् अर्हणां चक्रतुस्तस्याः पुष्पधूपाग्नितर्पणैः निराहारौ यताहारौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिं चैव निजगात्रासृगुक्षितम् एवं समाराधयतोः
त्रिभिर्वर्षैर्यदात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका देव्युवाच यत्प्रार्थ्यते त्वया भूप त्वया च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत् मार्कण्डेय उवाच ततो वव्रे नृपो राज्यम् अविभ्रंश्यन्यजन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं वव्रे निर्विण्णमानसः ममेत्यहमिति प्राज्ञः सङ्गविच्युतिकारकम् देव्युवाच स्वल्पैरहोभिर्नृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपूनस्खलितं तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्म देवाद्विवस्वतः सावर्णिको नाम मनुः भवान् भुवि भविष्यति वैश्यवर्य त्वया यश्च वरोऽस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरथक्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः एवं देव्या वरं लब्ध्वा सुरथक्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः ॐ